वाल्मीकि रामायणं बालकांडं अथ चतुस्त्रिंशः सर्गः। कृतोद्वाहे गते तस्मिन् ब्रह्मदत्ते च राघव अपुत्रः पुत्रलाभाय पौत्रे मिष्टिमकल्पयत् इष्टयां तु वर्तमानायां कुशनाभां महीपतिम् उवाच परमोदारः कुशो ब्रह्म सुतस्तदा पुत्रस्ते सदृशः पुत्र भविष्यति सुधार्मिकः गाधिं प्राप्स्यसि तेन त्वं कीर्तिं लोके च शाश्वतीं एव मुक्त्वा कुशो राम कुशनाभं महीपतिं जगामाकाशमाविश्य ब्रह्मलोकं सनातनं कस्यचित्त्वथ कालस्य कुशनाभस्य धीमतः यज्ञे परमधर्मिष्ठो गाधिरित्यैव नामतः स पिता मम काकुत्स्थ गादिः परमधार्मिकः कुशवंश प्रसूतोऽस्मि कौशिको रघुनन्दन पूर्वजा भगिनी चापि मम राघवसुव्रता नाम्ना सत्यवती नाम ऋचिके प्रतिपादिता सशरीरा गता स्वर्गं भर्ता रमनुवर्तिनी कौशिकी परमोदारा प्रवृत्ता च महानदी दिव्या पुण्योदका रम्या हिमवन्तमुपाश्रिता लोकस्य हितकार्यार्थं प्रवृत्ता भगिनी मम ततोऽहं हिमवत्पार्श्वे वसामि नियतः सुखं भगिन्यां स्नेहसंयुक्तः कौशिक्यां रघुनन्दन सा तु सत्यवती पुण्या सत्ये धर्मे प्रतिष्ठिता पतिव्रता महाभागा कौशिकी सरितांबरा अहम हि नियमादराम हित्वा ताम समुपागतः सिद्धाश्रम मनुप्राप्तः सिद्धोऽस्मि तव तेजसा ईशा रामा ममोत्पत्तिः स्वस्य वंशस्य कीर्तिता देशस्य हि महाबाहो यन्मां त्वं परिपृच्छ्यसि गतोर्धरात्रः काकुत्स्थ कथः कथयतो मम निद्रामभ्येहि भद्रं ते मा भूद् विघ्नोऽद्यनिहनः निस्पन्दास्तरवः सर्वे निलीना मृगप्रक्षिणः नैसेन तमसा व्याप्ता दिशश्च रघुनन्दन शनैर्विसृज्यते सन्ध्या नभो नेत्रैरिवावृतं नक्षत्रतारागहनं ज्योतिर्विरबभासते उत्तिष्ठते च सीतांशुः शशिलोकतमोऽनुदः हरार्दयन् प्राणिनां लोके मनांसि प्रभयाश्वया नैषणि सर्वभूतानि प्रचरन्ति ततस्त्वतः यक्षराक्षससङ्घाश्च रौद्राश्च पिशितासनः एवमुक्त्वा महातेजा विररामा महामुनिः साधु साध्वीति ते सर्वे मुनयोज्यभपूजयन् कौशिकानामयं वंशो मज्जन् धर्मपरः सदा ब्रह्मोपमा महात्मानः कुशवंश्यानरोत्तमः विशेषणे भवानेव विश्वामित्र महायशः कौशिकी सरितां श्रेष्ठा कुलोद्योतौ करीतव मुदितैर्मुनिसार्दूलैः प्रशस्तः कुशिकात्मजः रामोऽपि सह सौमित्रिः किञ्चिदागतविस्मयः प्रशस्य मुनिसार्दूलं निद्रां समुपसेवते। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे चतुस्त्रिंशः सर्गः।